नात्र खण्डनखण्डखाद्यमस्ति, न्यायभाष्यमस्ति, पातञ्जलभाष्यमस्ति, साङ्ख्यदर्शनादिकमस्ति, किमपि नास्ति। न कान्यपि पुस्तकानि अद्यत्वेपि अत्र प्रविशेयुः तर्हि तदात्वे केवलं तन्मस्तकस्थाः एव सर्वाः विद्याः खण्डनीयानि परशास्त्राणि च तादृशाः महानुभावाः हिमवर्षरविप्रभासः सन्तः अस्मिन्नेव गिरौ अस्यामेव गुहायाम् उपविष्टाः महान्ति व्याख्यानानि व्यररचन्निति तेजीयसां तेजः ऊहातीतं वर्तते। तादृशानां महानुभावानां सर्वज्ञकल्पानां टीकाकाराणां परमानुग्रहबलेन यथाशक्ति श्रीमन्यायसुधादयो ग्रन्थाः अस्माकं मस्तकस्थाः भवेयुः।